महिमातो जायांश्च पुरुखः पादोऽस्य विश्वाभूतानि त्रिपादस्यामृतं दिवि त्रिपादोर्ध्व उदयत्पुरुखः पादोऽस्येह भवत्पुनः ततो विक्वं व्यक्रामत्शासनान् शने अभि ततो विराडजायत विराजो अधिपुरुखः स जातो अत्यरिच्यत पश्चाद्भूमिमथो पुरः तस्माद्यज्ञाः सर्वभूतः संहृतं बृहदाज्यं पशुस्तां शक्रे वायव्यानारण्या ग्राम्याश्च ये तस्माद्यज्ञाः सर्वभूतरेचः सामानि जज्ञिरे छन्दाग्मुषि जज्ञिरे तस्मादजायत तस्मादश्वा अजायन्त जे केचो भयादतः गावो हजज्ञिरे तस्माज्जाता अजावयः तञ्जज्ञं बर्हिः प्रोक्षन् पुरुखं जातमग्रतः तेन देवा अयजन्त साध्यारिकश्च जे यत्पुरुखं व्यदधुः कतिधा व्यकल्पयन् मुखं किमस्यासीत् किं बाहु किमुरूपादा उच्येते ब्राह्मणोऽस्य मुखमासीत् बाहुराजन्यः कृतः ऊरू तदस्य यद्वैश्यः पदव्याकुशूद्रो अजायत चन्द्रमा मनसो जातश्चक्षोः सुऊर्जो अजायत श्रोत्राद्वायुश्च प्राणश्च मुखादग्निरजायत नाभ्या आसीदन्तरिक्षकुशीर्ष्णोर्द्यौः समवर्तत तद्भ्यां भूमृदिशः श्रोत्रात्तथा लोकान् अकल्पयन् यत्पुरुखेण हविखा देवा जज्ञमतन्वत वसन्तोऽस्यासीदाज्यङ्ग्रीह्मैर्मः शरद्धविः सप्तास्यासन् परिधयस्त्रिः सप्तसमिधः कृताः देवा यद्यज्ञन्तन्वान अबध्नन् पुरुखं पशुं यज्ञेन यज्ञमयजन्त देवास्तानि धर्माणि प्रथमान्यासन् केहनाकं महिमानः सचन्त यत्र पूर्वे साध्याः सन्ति देवाः द्यौः शान्तिरन्तरिक्षं शान्तिः पृथिवी शान्तिरापः शान्तिरोखधयः शान्तिः वनस्पतयः शान्तिर्विश्वे देवाः शान्तिर्ब्रह्म शान्तिः सर्वज्ञ शान्तिः शान्तिरेव शान्तिः सा मा शान्तिरेधि यतो यतः समीहसे ततो नो अभयं कुरु शन्नः कुरु प्रजाभ्यो भयन्नः त्वशुभ्यः सर्वेकां वा एकवेदाना कुरु सोजस्साम सर्वेकामैवैनमेतद्वेदानाकुविक्तसेनापि किञ्चति ओम शांति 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 सुशांतिर्होतु अमृताभिषेकोस्तु नहीं इससे पढ़ा ओम अतिभ्यः संहृतः पृथिवैरसाच्च विश्वकर्मणः समवर्तताग्रे तस्य त्वष्टा विदधद्रूपमेति तन्मर्त्यस्य देवत्वमाजानमग्रे वेदाहमेतं पुरुखं महन्तमादित्यवर्णं तमसः परस्तात् तमेव विदित्वाति मृत्युमेति नान्यः पन्था विद्यते यनाय प्रजापतिश्चरति गर्भे अन्तरजायमानो बहुधा विजायते तस्य योनिं परिपश्यन्ति धीरास्तस्मिन् हतस्रुभुवनानि विश्वा यो देवेभ्य आतपतिजो देवानां पुरोहितः पूर्वो जो देवेभ्यो जातो नमो रुचाय ब्राह्मये रुचं ब्राह्मं जनयन्तो देवाग्रे तदब्रुवन् यस्त्वैवं ब्राह्मणो विद्यात् तस्य देवासन्वशे श्रीष्यते लक्ष्मीश्च पत्न्यावहोरात्रे पार्श्वे नक्षत्राणि रूपमश्विनौ व्यात्तं निष्णन्निखाणां मयि खाण सर्वलोकं मयि खाण द्यौः शान्तिरन्तरिक्षं शान्तिः पृथिवी शान्तिः